अध्यक्ष महोदय अहं संस्कृतेन वक्तुम् इच्छामि, अनुमति मिलिष्यति वा? धन्यवाद। अद्य यत् विधेयकः केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रतिष्ठार्थं तद् विधेयकानां समर्थेन अहं किञ्चित् वक्तुम् इच्छामि। वास्तविकतया संस्कृत अस्माकं राष्ट्रस्य प्राण भवति। संस्कृतं विना भारतस्य कल्पनामपि असम्भवम्। माननीयः कानी मूजी महोदयानां प्रति मम मनसि बहु श्रद्धा अस्ति, सा तु अत्यन्तवरिष्ठ सांसद, परन्तु संस्कृतं तमिल् मध्ये किञ्चिदपि विवादं नास्ति। अहं ज्ञातुं न पारयामि किमर्थं तेषां मध्ये असन्तोषं जातं। संस्कृतं भवति न केवल भारतस्य, समग्रविश्वस्य भाषाणां जननी। अस्माकं लाटिन्, ग्रीक्, आङ्ग्लो भाषा अपि संस्कृतसम्भवा। उडिया भाषा तु संस्कृतस्य निकटतमा भाषा, परन्तु लाटिन् ग्रीक् अपि अस्माकं संस्कृतभाषायां वयं मातुः शब्दानां प्रयोगं कुर्मः। माता, मातर, मातर शब्दतः माटर्, माटर् ग्रीक् लाटिन् मध्ये भूत्वा मादर शब्दतः आविर्भाव, शब्दस्य आविर्भावः भवति। तथैव वयं पितर् शब्द प्रयोगं कुर्मः, फादर् निमित्तं पितर् शब्द, परन्तु आङ्ग्लभाषायाः ध्वनिविज्ञानम् अत्यन्तम् अपूर्णं। ते त उच्चारणं कर्तुं न पारयन्ति, टी वर्णेन ते ट उच्चारणं कुर्वन्ति। पीतर शब्दस्य ते पीटर रूपेण प्रयोगं कृतवन्तः। 50 वर्षात् पूर्वम् आङ्ग्लो साहित्ये वयं पीटर शब्दानां बहुल प्रचलनं दृष्टवन्तः। पीटर माध्यमेन लाटिन् ग्रीक् मध्ये पाटर् पीटर् भूत्वा आङ्ग्लभाषायाम् अपि कतिचित् पद्यसाहित्ये पीटर शब्दस्य प्रचलनं आसीत्, इदानीं फादर् ते कथयन्ति। तथैव भ्रातर शब्दतः ब्रदर्, द्वितर शब्दतः डटर्, पथ शब्दतः पाथ, पञ्च शब्दतः पञ्च, मानव शब्दतः म्यान्, गौ शब्दतः काव्, नाम शब्दतः नेम्। तथैव सहस्राधिक संस्कृत आङ्ग्लो शब्दाः साक्षात् संस्कृतसाहित्यतः आगच्छन्ति। संस्कृतस्य प्राचीनता विषये कापि विवादं नास्ति। इदानीं संस्कृतस्य सर्वाधिक प्रामाणिकव्याकरणं भवति पाणिनिव्याकरणं। पाणिनिव्याकरणे बहुविधपूर्वव्याकरणानाम् उदाहरणम् अस्ति, अतः पाणिनिव्याकरण आदिव्याकरणं न भवति। परन्तु वेदानाम् अध्ययननिमित्तं पाणिनिमहोदयानाम् अष्टाध्यायी पठनं अत्यन्तपरिहार्यं। यथा अस्माकं वेदाङ्गते कथयन्ति कल्पनिरूप्यछन्दज्योतिषशिक्षाव्याकरणं, तथैव पाणिनिव्याकरणस्य अध्ययनम् अत्यन्तम् आवश्यकं। परन्तु लोकव्यवहारार्थ पाणिनिव्याकरणस्य आवश्यकता किञ्चिदपि नास्ति। विना व्याकरणमपि वर्तं वयं सम्भाषणं कर्तुं पारयामः। अहमपि आनुष्ठानिकरूपेण किञ्चित् महाविद्यालये संस्कृतं न पठितवान्, परन्तु यदि वयं द्रक्ष्यामः तर्हि पाणिनिव्याकरणस्य आविर्भावकालः भवति प्रायतः 14 BC, अर्थात् 3500 वर्षात् पूर्वं पाणिनिव्याकरणस्य आविर्भावः। इतः पूर्वं व्याकरणास्सन्ति, पाणिनि तेषाम् उदाहरणमपि दास्यन्ति, परन्तु व्याकरणानां पूर्वभाषाणाम् आविर्भावः भवति। प्रथमतया भाषा, तदुपरि व्याकरणम्, अर्थात् ग्रामर् फालोस् दि लाङ्ग्वेज्। संस्कृतभाषा अत्यन्तप्राचीनभाषा, तमिल् भाषायाः संस्कृतभाषाणां सह बहु सामञ्जस्य भवति। समग्रभारतीयभाषा, समग्रविश्वभाषा, राशियन्, लाटिन्, ग्रीक् भाषाणां जननी भवति संस्कृतभाषा, अस्माकं कृते गर्वस्य गौरवस्य कारणं। परन्तु जनाः कथयन्ति संस्कृतं पठित्वा किं करिष्यामः, किम् उदरपोषणं भविष्यति वा, न उद्योगं मिलिष्यति वा, अर्थोपार्जनं भविष्यति वा, किम् आङ्ग्लभाषा पठित्वा उदरस्य उदरपोषणस्य ग्यारण्टि अस्ति वा, विज्ञानं पठित्वा उदरस्य ग्यारण्टि अस्ति वा? उदरपोषणं मानवनिमित्तम् अत्यन्तपरिहार्यम्, आवश्यकं, परन्तु मानवजीवनस्य ध्येयः कदापि भवितुं न पारयति। पशु उदर आश्रितजीवनं भवति पशूनां, मानवस्य जीवनं भवति एकमहत्तरचेतनायाः अभिव्यक्तिनिमित्तं मानवजीवनस्य आविर्भावः भवति। अतः यदि वयं संस्कृतं पठामः तर्हि संस्कृतमाध्यमेन उदरपोषणस्य ग्यारण्टि अस्ति। यदि वास्तुशास्त्रं पठामः, इदानीम् अस्माकं देशात् कतिपय जनाः गत्वा विदेशे लक्षरूप्यकाणि उपार्जनं कुर्वन्ति, देशे च कुर्वन्ति। यदि योगशास्त्र अध्ययनं कुर्मः सम्यक् रूपेण तरी देशे विदेशे च बहुधनोपार्जनं कर्तुं पारयामः। यदि आयुर्वेदं पठामः, यदि उद्योगं मिलिष्यति अथवा आत्मनियुक्ति कर्तुं पारयामः फार्मासि निर्माय। यदि कर्मकाण्डं पठामः तर्हि विदेशे प्रवासी भारतीयानाम् आवश्यकता पूर्तिनिमित्तं ते निरन्तरक्रन्दनं कुर्वन्ति, बहुधनोपार्जनं कर्तुं पारयामः। साहित्यव्याकरणादि पठित्वा अस्माकं देशे विद्यालये, महाविद्यालये, विश्वविद्यालये तु उद्योगं मिलितुं पारयति। परन्तु संस्कृतमाध्यमेन जीवनस्य मूल्यबोधानां प्रचारं कर्तुं पारयामः, स्वकीय अनुभूतिः अपि भवितुं पारयामः। यदि पश्यतु
संस्कृत साहित्य अस्ति माता भूमि पुत्रम पृथिव्या सया त्याग समय भूमाता प्रति कृतज्ञता ज्ञापयित्वा भूमि स्पर्शम कृत्वा पंचनिमिति वयम कथयाम माता भूमि पुत्रम पृथिव्या समुद्र वसने देवी पर्वत स्तन मंडले विष्णु पत्नी नमस्तव्यम पाद स्पर्शम क्षमस्व मे श्री रामचंद्र ने उक्तम अपि स्वर्णमयी लंका नमे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसे तरी मातृभक्ति देशभक्ति संस्कृत साहित्य अस्ति गुरु भक्ति अपि गुरु ब्रह्मा गुरु विष्णु अस्ति मातृदेवो वा पितृदेवो वा अतिथिदेवो वा आचार्य देवो अस्माकं वेदः कथयन्ति तथैव गावो विश्वस्य मातरः कथयति संस्कृतभाषा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया ईश्वरः सर्वभूतानां हृदये से अर्जुन तिष्ठति अर्थात मानवीय मूल्यबोधानां भंडार भवति अस्माकं संस्कृत साहित्य यदि वयं कथयामः सर्वाधिक विज्ञानसम्मता भाषा रूपेण संस्कृत इदानीं विश्वविदितम् अहम् एक अस्माकम् उत्कलप्रदेशे एक उच्चशिक्षा सचिव महोदयानां सह एक वारं बहु तर्क सञ्जातः संस्कृतं निर्वासन निमित्तं सः एक निर्णयं कृतवन्तः तदैव बहु संस्कृत अध्यापकः मत्कृते कथितवन्तः अहम् आगत्य तत्र गयं सः कथयति संस्कृतभाषा प्राचीनभाषा कथम् आधुनिकभाषा भविष्यति अहं कथितवान् ब्रजेन्द्रनाथशील महोदयेन एक पुस्तकेन लिखितम् इण्डिया इस् एवर् एजिङ्ग् बट् नेवर् ओल्ड् तथैव संस्कृत सर्वाधिक प्राचीन भाषा भूत्वापि इदानीम् अनंत तारुण्यस्य अक्षय तेजसा हिमाद्रिवत विद्यमानम् अस्ति सा नित्य नवीना सा सर्वाधिक प्राचीन संस्कृत वृद्धा भवितुं न पारयति यथा अस्माकं हिमालय कदापि वृद्धा भवितुं न पारयति नित्य तारुण्यस्य अनंत तेजसा विद्यमानम् अस्ति अहं कथा कथयति आधुनिक भाषानां कापि वैशिष्ट्यं अस्ति अहं कथवान् किं वैशिष्ट्यं सः कथयति विज्ञानसम्मता भाषा अहं कथयति किम् अहं कथयामि कृपया लिखतु जी एच ओ टी आई किं भविष्यति सः कथयति घोटी भविष्यति अहं कथयामि अहं राफ अहं फिस इत्यादि कथयामि ऑनरेबल मिनिस्टर विल विल डिस्कस द लैंग्वेज सेपरेटली सर निमेषोदय सर निमेषोदय सर इदानीं विदेशे संस्कृतस्य समादर बहु भवति अस्माकं देशे जनाः संस्कृतेन सम्भाषणं कर्तुं न पारयन्ति भारत संस्कृतस्य जन्मस्थान सर सर अस्माकं वेदोपनिषदादि अस्माकं सर व्यासदेवेन वेदानां संकलनं कृतवन्तः वेद रचित ग्रन्थ न भवति वेद श्रुत्वा श्रुत्वा गुरु परम्परा क्रमेण श्रुति वेद श्रुतिरूपेण प्रचलितम् आसीत् वेदस्य आविर्भाव काल कोऽपि कथितुं न पारयति प्रामाणिकतापूर्वक व्यासदेव पञ्चसहस्रात् वर्ष पूर्वं चिन्तितवान् कि जनानां श्रुतिशक्ति इदानीं ह्रास भवति तर्हि लिपिरूपेण देवनागरी लिपि माध्यमेन स लिखितवन्तः वेदानाम् एडिटर् भवति ऋषय मन्त्रद्रष्टारं न तु वेदस्य कारणं न कश्चित् वेदकर्तारं वेद स्मर्ता चतुर्मुखं सर्वमेव संस्कृतेन अष्टादश पुराणादि संस्कृतेन लिखितं पञ्चदशी भवतु विवेकचूडामणि भवतु मोहमुद्गर भवतु सङ्ख्यकारिका भवतु षड्दर्शनसङ्ग्रहः भवतु सिद्धान्तद्रवणो भवतु सर्वमेव संस्कृतेन सर् किम् एतानि सर्वाणि शास्त्राणि त्यक्त्वा भारतस्य कल्पना वयं कर्तुं पारयामः वा संस्कृतं विना अस्माकम् आत्मपरिचितिः अपि ज्ञातुं न पारयामः संस्कृतविश्वविद्यालयमाध्यमेन एक ऐतिहासिक कार्यं भवति नरेन्द्रमोदी अस्माकं यशस्वी प्रधानमन्त्रिणां मानवसम्बलविकासमन्त्रीमहोदयानां कृते अहं धन्यवादः दातुं भाषामपि न प्राप्तवान् सर् सर् निमेषोदयं सर् संस्कृतस्य अधोगतिकारण संस्कृतस्य अनादरकारणात् भारतस्य अधोगति अभवत् अतः संस्कृतस्य समादरमाध्यमेन राष्ट्रस्य पुनरभ्युत्थानं भविष्यति सर् एक अस्माकं पूर्वतन प्रधानमन्त्री विदेश गत्वा कथयति इदानीं सः मृतः सः कथितवान् अस्माकं न कोऽपि संस्कृति अस्माकं मिलिजुलि संस्कृति अस्माकं न कोऽपि राष्ट्र अस्माकं राष्ट्रसङ्घ अस्माकं न कोऽपि देश अस्माकम् उपमहादेश सर् भारत इतिहासस्य निष्पक्षविश्लेषणं कृत्वा एतत् तर्कस्य असारता वयं ज्ञातुं पारयामः सर् उडिया बिहारी बेङ्गाली तमिल् तेलुगु सर्वे मिलित्वा एकमहान् राष्ट्रस्य सङ्गीतगानं कुर्वन्ति संस्कृतस्य ध्वनितरङ्गमाध्यमेन वातावरणशुद्धं भवति मनसि प्रफुल्लता आगच्छति विविधरोगाणाम् उपशमं भवति एतत्तु विज्ञानसिद्धसत्यं भवति सर् यथा एकवृक्षस्य शाखा प्रशाखादि फलपुष्प सर्व बाह्यदृष्ट्या भिन्न दृश्यते परन्तु समान खाद्यसार जीवन समग्र सर्वाङ्ग पुष्टं करोति तथैव धन्यवाद धन्यवाद तथैव सर थैंक यू धन्यवाद तथैव सर निमेषोदय मंत्री जी सर उत्कल उत्कल देश से आते हैं जहां दो विभूतियों के बारे में काफी चर्चा होती है सर निमेषोदय सर तथैव तथैव सर
संस्कृत भाषा समग्र सहस्राधिक सर संस्कृत भाषा सहस्राधिक भारतीय भाषा नाम जननी भवती सर सर कहते संस्कृत वाला सर सर सचिव महोदय मत्कृते कथितवान जे संस्कृत भाषा इलास्टिक लैंग्वेज न होती अहम एक उदाहरण दाश्यामि सर आंग्लो भाषा यदि वयम कथयामि रामो इज गोइंग होम बाय रोड सर संस्कृत भाषा किम भविष्यति रामो मार्गेण गृहं गच्छति सर आंग्लो भाषा माध्यमेन किम भाषानम एक वाक्य से पुनर्गठन कर्तुं पारयवा न कर्तुं पारयवा केवल राम इज गोइंग होम बाय रोड परंतु संस्कृत भाषा हम चतुर्विंशति प्रकारेण वाक्य गठन कर्तुं पारयामि राम मार्गेण गृहं गच्छति राम गच्छति गृहं मार्गेण गृहं राम गच्छति मार्गेण मार्गेण राम गृहं गच्छति चतुर्विंशति सर्वमेव समस्त वाक्य व्याकरण दृष्ट्या शुद्धं सर पृच्छतु सर्व समस्त वाक्य व्याकरण दृष्ट्या शुद्धं सर ईदृशी नमनीय भाषा सुंदरा भाषा मधुरा भाषा लालित्यमयी भाषा संगीतमयी भाषा ध्वनि विज्ञान समन्वित भाषा अत्यंत मार्जित संस्कारित भाषा सर सर विनम्रता पूर्वक हम निवेदन करिए सर सर स्वामी विवेकानंद ब्यूटी सर एक वाक्य इंडियन लैंग्वेज सर इट्स नॉट नॉट एंग्लो लैंग्वेज दैट्स व्हाट ही इज सेइंग स्वामी विवेकानंद ऑफ इंडियन लैंग्वेज सर स्वामी विवेकानंद कथयति संस्कृत प्रेस्टीज इन इंडिया संस्कृत भारते गौरवस्य विषय परंतु इदानीं प्रमाणितं संस्कृत समग्र विश्वे गौरवस्य विषय स कथयति वेदेषु श्रूयते आशिष्टो दृढिष्टो बलिष्ठो मेधावी अर्थात् दृढ़ बलवान बुद्धिमान उत्साहयुक्तश्च नरः एव ईश्वरं प्रतिगन्तुं समर्थो भवति भावी जीवनम निश्चेतुम अयमेवी काल अतो हम ब्रवीमि अस्यामेव उत्फुल्लायां युवावस्थायां नवोत्साह भरिते काले कार्यं कुरुत यथा यत् पुष्प मानव अमृतितम प्रत्यग्रोपहृतम अशुष्कम च तदेव भगवतः परमेश्वरस्य चरण समर्पिते ततु तदेव स्वीकरोति धन्यवाद अतः आगच्छन्तु सर्वे मिलित्वा दलगत राजनीति ऊर्ध्वं गत्वा राष्ट्रीय एकात्मता निमित्त संस्कृत विश्वविद्यालयस्य प्रतिष्ठा निमित्तं समर्थनं ज्ञापयाम भारते इतिहासस्य नव निर्माण करिष्यामि इति कथित्वा विरमामि जयतु संस्कृतं जयतु भारतम्।